था। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच, ज्ञायति चेत् कर्मणस्ते मता बुद्धे जनार्दन, तत् किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे, तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच, लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां, कर्मयोगेन योगिनां। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते, न च संन्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत्। कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते। यस्मिन्द्रियाणि मनसा नियम्यारभते अर्जुन, कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मज्ञयोः कर्मणः, शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः, तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञाः प्रजा सृष्ट्वा उरोवाच प्रजापतिः, अनेन प्रसविष्यध्वं एषवोत्तिष्ठकामधुक। देवान् भावयतानेन ते देवा भावयन्तु वः, परस्परं भावयन्तः श्रेयः परमवाच्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः, तैर्दत्तान् प्रदाय यो भुङ्क्ते तेन एव सह। यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वशिल्विषैः, भुञ्जते ते त्वघं पापाः ये पचन्ति आत्मकारणात्। अन्नात् भवन्ति पूतानि पर्जन्यादन्नसम्भवः। यज्ञ भवति पर्जन्यादन्न संभवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवः, तस्मात् सर्वगतं ब्रह्म कार्यं नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः। अघायुरेन्द्रिया रामः मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः, आत्मन्येव च सन्तुष्टः। तस्य कार्यं न विद्यते नैव तस्य कृते नाथः, नाकृते नेह कश्चन, न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मात् असक्तः सततं कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः, कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः। लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हति, यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः। स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन, नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि।
यदि ह्यहम् न वर्तेयम् जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्याम् कर्म चेदहम् शङ्करस्य च कर्तास्याम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसः तथा यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः लिकेषु लोकसंग्रहम् न बुद्धिभेदं जनयेद् अज्ञानं कर्मसंगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचर प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मद्वान् सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्तान् कृत्स्नविन्द विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्म चेदहम् चेतसा निराशे निर्ममो भूत्वा युध्यस्वविगतज्वरः यमे मतमिदं नित्यम् अनुतिष्ठन्ति मेनवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मेनवाः मे मतं श्रद्धा सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेदहम् चेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानि भूतानि न ग्रह किं करिष्यति इन्द्रियस्यार्थे आत्मज रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् सधने निधनं श्रेयः परधर्मात् स्वनुष्ठितात् परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वा श्नेय किं बलादिव नियोजितः श्रीभगवान् उवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्ध्येनमिह वैरिणा धूमेन व्रियते वह्निः यथा दर्शो मलेन च धूलबेनावृतो गर्भः तथा देनेदमावृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणम् कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनो बुद्धिः
इन्द्रियाणि पराण्याहुः इन्द्रियैभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो विद्येन कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मणो योगो नाम तृतीयोऽध्यायः।